अहम वदामि भवन्तः अनुवदन्ति। हितोपदेश यो पुस्तकलाई आफ्नो अगाडि राखेर जुसुकैले पनि पाठको अभ्यास गर्न सक्दछ र मङ्गलाचरणबाट हामी पाठ गर्दैछौँ। दोहोऱ्याउनु होला साथमा। सिद्धि साध्ये सतामस्तु प्रसादात् तस्य धूर्जटे। सिद्धि साध्ये सतामस्तु प्रसादात् तस्य धूर्जटे। जाह्नवी फेनलेखेव यन्मूर्ध्नि शशिनक्कला। जाह्नवी फेनलेखेव यन्मूर्ध्नि शशिनक्कला। श्रुतो हितोपदेशोऽयं पाटवं संस्कृतोक्तिषु। श्रुतो हितोपदेशोऽयं पाटवं संस्कृतोक्तिषु। वाचां सर्वत्र वैचित्र्यं नीतिविद्यां ददाति च। वाचां सर्वत्र वैचित्र्यं नीतिविद्यां ददाति च। अजरामरवत् प्राज्ञो विद्यामर्थं च चिन्तयेत्। अजरामरवत् प्राज्ञो विद्यामर्थं च चिन्तयेत्। गृहीत इव केशेषु मृत्युना धर्ममाचरेत्। गृहीत इव केशेषु मृत्युना धर्ममाचरेत्। सर्वद्रव्येषु विद्यैव द्रव्यमाहुरनुत्तमम्। सर्वद्रव्येषु विद्यैव द्रव्यमाहुरनुत्तमम्। आहार्यत्वादनर्घत्वाद् अक्षयत्वाच्च सर्वदा। आहार्यत्वादनर्घत्वाद् अक्षयत्वाच्च सर्वदा। संयोजयति विद्यैव नीचगापि नरं शरीत्। संयोजयति विद्यैव नीचगापि नरं शरीत्। समुद्रमिव दुर्धर्षं नृपं भाग्यमतः परम्। समुद्रमिव दुर्धर्षं नृपं भाग्यमतः परम्। विद्या ददाति विनयं विनयात् याति पात्रताम्। विद्या ददाति विनयं विनयात् याति पात्रताम्। पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। पात्रत्वात् धनमाप्नोति धनात् धर्मं ततः सुखम्। विद्या शस्त्रस्य शास्त्रस्य द्वे विद्ये प्रतिपत्तये। विद्या शस्त्रस्य शास्त्रस्य द्वे विद्ये प्रतिपत्तये। आद्या हास्याय वृद्धत्वे द्वितीया द्रियते सदा। आद्या हास्याय वृद्धत्वे द्वितीया द्रियते सदा। यन्न विभाजने लग्नः संस्कारो नान्यथा भवेत्। यन्न विभाजने लग्नः संस्कारो नान्यथा भवेत्। कथाच्छलेन बालानां नीतिस्तदिह कथ्यते। कथाच्छलेन बालानां नीतिस्तदिह कथ्यते। मित्रलाभः सुहृद्भेदो विग्रहः सन्धिरेव च। मित्रलाभः सुहृद्भेदो विग्रहः सन्धिरेव च। पंचतन्त्रात् तथान्यस्मात् ग्रन्थादाकृष्य लिख्यते। पंचतन्त्रात् तथान्यस्मात् ग्रन्थादाकृष्य लिख्यते। अनेक संशयोच्छेदी परोक्षार्थस्य दर्शकम्। अनेक संशयोच्छेदी परोक्षार्थस्य दर्शकम्। सर्वस्य लोचनं शास्त्रं यस्य नास्त्यन्ध एव सः। सर्वस्य लोचनं शास्त्रं यस्य नास्त्यन्ध एव सः। यौवनं धनसम्पत्तिः प्रभुत्वमविवेकिता। यौवनं धनसम्पत्तिः प्रभुत्वम् अविवेकिता। एकैकमप्यनर्थाय किमु यत्र चतुष्टयम्। एकैकमप्यनर्थाय किमु यत्र चतुष्टयम्। कोऽर्थपुत्रेण जातेन यो न विद्वान्न धार्मिकः। कोऽर्थपुत्रेण जातेन यो न विद्वान्न धार्मिकः। काणेन चक्षुषा किं वा
चक्षुपीडैव केवलम् प्राणेन चक्षुषा किं वा चक्षुपीडैव केवलम् अजातमृतमूर्खाणां वरमाद्यौ न चान्तिमः अजातमृतमूर्खाणां वरमाद्यौ न चान्तिमः सकृद्दुःखकरावाद्यौ अन्तिमस्तु पदे पदे सकृद्दुःखकरावाद्यौ अन्तिमस्तु पदे पदे सजातो येन जातेन याति वंशसमुन्नतिम् सजातो येन जातेन याति वंशसमुन्नतिम् परिवर्तिनि संसारे मृतः को वा न जायते परिवर्तिनि संसारे मृतः को वा न जायते गुणिगणगणनारम्भे न पतति कठिनेषु सम्भ्रमाद्यस्य गुणिगणगणनारम्भे न पतति कठिनेषु सम्भ्रमाद्यस्य तेनाम्बा यदि सुतिनि वदवन्द्या कीदृशी भवति तेनाम्बा यदि सुतिनि वदवन्द्या कीदृशी भवति दाने तपसि शौर्ये च दाने तपसि शौर्ये च यस्य न प्रथितं मनः दाने तपसि शौर्ये च यस्य न प्रथितं मनः विद्यायामर्थलाभे च मातुरुच्चार एव शः विद्यायामर्थलाभे च मातुरुच्चार एव शः वरमेको गुणीपुत्रो न च मूर्खशतान्यपि वरमेको गुणीपुत्रो न च मूर्खशतान्यपि एकश्चन्द्रस्तमोहन्ति न च तारागणोऽपि च एकश्चन्द्रस्तमोहन्ति न च तारागणोऽपि च पुण्यतीर्थे कृतं येन तपक्वाप्यति दुष्करम् पुण्यतीर्थे कृतं येन तपक्वाप्यति दुष्करम् तस्य पुत्रो भवेद्वश्यः समृद्धो धार्मिकः सुधीः तस्य पुत्रो भवेद्वश्यः समृद्धो धार्मिकः सुधीः अर्थागमो नित्यमरो गीता च प्रिया च भार्या प्रियवादिनी च अर्थागमो नित्यमरो गीता च प्रिया च भार्या प्रियवादिनी च वश्यश्च पुत्रोऽर्थकरी च विद्या षड्जीवलोकेषु सुखानि राजन् वश्यश्च पुत्रोऽर्थकरी च विद्या षड्जीवलोकेषु सुखानि राजन् को धन्यो बहुभिः पुत्रैः कुशलापूरणाढकैः को धन्यो बहुभिः पुत्रैः कुशलापूरणाढकैः वरमेककुलालम्बी यत्र विश्रूयते पिता वरमेककुलालम्बी यत्र विश्रूयते पिता ऋणकर्ता पिता शत्रुः माता च व्यभिचारिणी ऋणकर्ता पिता शत्रुः माता च व्यभिचारिणी भार्या रूपवती शत्रुः पुत्रशत्रुरपण्डितः भार्या रूपवती शत्रुः पुत्रशत्रुरपण्डितः यस्य कस्य प्रसूतोऽपि गुणवान् पूज्यते नरः यस्य कस्य प्रसूतोऽपि गुणवान् पूज्यते नरः धनुर्वंशविशुद्धोऽपि निर्गुणः किं करिष्यति धनुर्वंशविशुद्धोऽपि निर्गुणं किं करिष्यति आहा पुत्रकनादीतं गता श्वेतासु रात्रिषु आहा पुत्रकनादीतं गता श्वेतासु रात्रिषु तेन त्वं विदुषां मध्ये पङ्के गौरिवसीदसि तेन त्वं विदुषां मध्ये
पङ्के गौरिव सीदसि आहारनिद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणाम् आहारनिद्रा भयमैथुनं च सामान्यमेतत् पशुभिर्नराणाम् धर्मो हि तेषामधिको विशेषो धर्मेण हीना पशुभिः समानाः धर्मो हि तेषामधिको विशेषो धर्मेण हीना पशुभिः समानाः धर्मार्थकाममोक्षाणां यस्यैकोऽपि न विद्यते धर्मार्थकाममोक्षाणां यस्यैकोऽपि न विद्यते अजागलस्तनस्येव तस्य जन्म निरर्थकम् अजागलस्तनस्येव तस्य जन्म निरर्थकम् आयुः च वित्तं च विद्या निधनमेव च आयुः च वित्तं च विद्या निधनमेव च पञ्चैतान्यपि सृज्यन्ते गर्भस्थस्यैव देहिनः पञ्चैतान्यपि सृज्यन्ते गर्भस्थस्यैव देहिनः अवश्यं भाविनो भावा भवन्ति महतामपि अवश्यं भाविनो भावा भवन्ति महतामपि नग्नत्वं नीलकण्ठस्य महाहिशयनं हरेः नग्नत्वं नीलकण्ठस्य महाहिशयनं हरेः यद्भावि न तद्भावि भावि चेन्न तदन्यथा यद्भावि न तद्भावि भावि चेन्न तदन्यथा इति चिन्ताविषग्नोऽयम् अगदः किन्न पीयते इति चिन्ताविषग्नोऽयम् अगदः किं न पीयते यथा ह्येकेन चक्रेण न रथस्य गतिर्भवेत् यथा एकेन चक्रेण नरकस्य गतिर्भवेत् तथा पुरुषकारेण विना दैवं न सिद्ध्यति तथा पुरुषकारेण विना दैवं न सिद्ध्यति पूर्वजन्मकृतं कर्म तद्दैवमिति कथ्यते पूर्वजन्म कृतं कर्म तद्दैवमिति कथ्यते तस्मात् पुरुषकारेण यत्नं कुर्यादतन्द्रितः तस्मात् पुरुषकारेण यत्नं कुर्यात् तन्द्रितः न दैवमपि सञ्चिन्त्य त्यजेदुद्योगमात्मनः न दैवमपि सञ्चिन्त्य त्यजेदुद्योगमात्मनः अनुद्योगेन तैलानि तिलेभ्यो नाप्तुमर्हति अनुद्योगेन तैलानि तिलेभ्यो नाप्तुमर्हति उद्योगिनं पुरुषसिंहमुपैति लक्ष्मीः दैवेन देयमिति का पुरुषा वदन्ति उद्योगिनं पुरुषसिंहमुपैति लक्ष्मीः दैवेन देयमिति का पुरुषा वदन्ति दैवं निहत्य कुरु पौरुषमात्मशक्त्या यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः दैवं निहत्य कुरु पौरुषमात्मशक्त्या यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः यथा मृत्पिण्डतः कर्ता कुरुते यद्यदिच्छति यदा चिन्तता कर्ता कुरुते यद्यदिच्छति एवमात्मकृतं कर्म मानव प्रतिपद्यते एवमात्मकृतं कर्म मानव प्रतिपद्यते काकतालीयवत् प्राप्तं दृष्ट्वापि निधिमग्रतः काकतालीयवत् प्राप्तं दृष्ट्वापि निधिमग्रतः न स्वयं दैवमादत्ते पुरुषार्थमपेक्षते न स्वयं दैवमादत्ते पुरुषार्थमपेक्षते उद्यमेन हि सिद्ध्यन्ति
कार्याणि न मनोरथैः उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः माता शत्रुपिता वैरी येन बालो न पाठितः माता शत्रुपिता वैरी येन बालो न पाठितः न शोभते सभा मध्ये हंस मध्ये बको यथा न शोभते सभा मध्ये हंस मध्ये बको यथा रूपयौवनसम्पन्ना विशालकुलसम्भवाः रूपयौवनसम्पन्ना विशालकुलसम्भवाः विद्याहीना न शोभन्ते निर्गन्धा इव किंशुकाः विद्याहीना न शोभन्ते निर्गन्धा इव किंशुकाः पुस्तकेषु च नाधीतं गुरुसन्निधौ पुस्तकेषु च नाधीतं गुरुसन्निधौ न शोभते सभा मध्ये जारगर्भ इव स्त्रियाः न शोभते सभा मध्ये जारगर्भ इव स्त्रियाः काच काञ्चन संसर्गात् धत्ते मारकतीं द्युतिं काञ्चन संसर्गात् धत्ते मारकतीं द्युतिं तथा सत्सन्निधानेन मूर्खो याति प्रवीणताम् तथा सत्सन्निधानेन मूर्खो याति प्रवीणताम् हीयते हि मतिस्तात हीनैः सह समागमात् हीयते हि मतिस्तात हीनैः सह समागमात् समैश्च समतामेति विशिष्टैश्च विशिष्टताम् समैश्च समतामेति विशिष्टैश्च विशिष्टताम् न द्रव्ये निहिता काचित् क्रिया फलवती भवेत् न द्रव्ये निहिता काचित् क्रिया फलवती भवेत् न व्यापारशते नापि सुखवत् पाठ्यते वकः न व्यापारसतेनापि सुखवत् पाठ्यते वकः अस्मिस्तु निर्गुणं गोत्रे नापत्यमुपजायते अस्मिन्सु निर्गुणं गोत्रे नापत्यमुपजायते आकरे पद्मरागाणां जन्म काचमणे कुतः आकरे पद्मरागाणां जन्म काचमणे कुतः कीटोऽपि सुमनः सङ्गात् आरोहति सतां शिरः कीटोऽपि सुमनः सङ्गात् आरोहति सतां शिरः अस्मापि याति देवत्वं महद्भिषु प्रतिष्ठितः अस्मापि याति देवत्वं महद्भिषु प्रतिष्ठितः यतोदयगिरेर्द्रव्यं सन्निकर्षेण दीप्यते यतोदयगिरेर्द्रव्यं सन्निकर्षेण दीप्यते तथा सत्सन्निधानेन हीनवर्णोऽपि दीप्यते तथा सत्सन्निधानेन हीनवर्णोऽपि दीप्यते गुणा गुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः गुणज्ञेषु गुणा भवन्ति ते निर्गुणं प्राप्य भवन्ति दोषाः आस्वाद्यतो या प्रवहन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयाः आस्वाद्यतो या प्रवहन्ति नद्यः समुद्रमासाद्य भवन्त्यपेयः काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् काव्यशास्त्रविनोदेन कालो गच्छति धीमताम् व्यसनेन च मूर्खाणां निद्रया कलहेन वा व्यसनेन च मूर्खाणां निद्रया कलहेन वा असाधना वित्तहीना
बुद्धिमन्तः सुहृत्तमाः असाधना वित्तहीना बुद्धिमन्तः सुहृत्तमाः साधयन्त्याशु कार्याणि काककूर्ममृगाकुवत् साधयन्त्यासु कार्याणि काककूर्ममृगाकुवत् शोकस्थानसहस्राणि भयस्थानशतानि च शोकस्थानसहस्राणि भयस्थानशतानि च दिवसे दिवसे मूढम् आविशन्ति न पण्डितम् दिवसे दिवसे मूढम् आविशन्ति न पण्डितम् उत्थायोत्थाय बुद्धव्यं महद्भयमुपस्थितम् उत्थायोत्थाय बोधव्यम् महद्भयमुपस्थितम् मरणव्याधिशोकानां किमद्य निपतिष्यति मरणव्याधिशोकानां किमद्य निपतिष्यति कङ्कणस्य तु लोभेन मग्नः पङ्केषु दुस्तरे कङ्कणस्य लोभेन मग्नः पङ्केषु दुस्तरे वृद्धव्याघ्रेण सम्प्राप्तः पथिकः सन्मृतो यथा वृद्धव्याघ्रेण सम्प्राप्तः पथिकः सन्मृतो यथा अनिष्टादिष्टलाभेऽपि न गतिर्जायते शुभा अनिष्टादिष्टलाभेऽपि न गतिर्जायते शुभा यत्रास्ते विषसंसर्गो मृतं तदपि मृत्यवे यत्रास्ते विषसंसर्गो मृतं तदापि मृत्यवे असंशयमनारुह्य नरो भद्राणि पश्यति न संशयमनारुह्य नरो भद्राणि पश्यति संशयं पुनरारुह्य यदि जीवति पश्यति संशयं पुनरारुह्य यदि जीवति पश्यति ईज्याध्ययनदानानि तपःसत्यं धृतिक्षमा निजानानि तपःसत्यं धृतिक्षमा अलोभ इति मार्गोऽयं धर्मस्याष्टविधः स्मृतः अलोभैति मार्गोऽयं धर्मस्याष्टविधः स्मृतः तत्र पूर्वश्चतुर्वर्गो दम्भार्थमपि सेव्यते तत्र पूर्वचतुर्वर्गो दम्भार्थमपि सेव्यते उत्तरस्तु चतुर्वर्गो महात्मन्येव तिष्ठति उत्तरस्तु चतुर्वर्गो महात्मन्येव तिष्ठति गतानुगतिको लोकः कुट्टनीमुपदेशिनीम् गतानुगतिको लोकः कुट्टनीमुपदेशिनीम् प्रमाणयति नो धर्मे यथा गोघ्नमपि द्विजम् प्रमाणयति नो धर्मे यथा गुणमपि द्विजम् मरुत्स्थल्यां यथा वृष्टिः क्षुधार्ते भोजनं तथा मरुस्थल्यां यथा वृष्टिः क्षुधार्ते भोजनं तथा दरिद्रे दीयते दानं सफलं पाण्डुनन्दनः दरिद्रे दीयते दानं सफलं पाण्डुनन्दनः प्राणायतात्मनो भीष्टा भूतानामपि ते तथा प्राणायतात्मनो विष्टा भूतानामपि ते तथा आत्मौपम्येन भूतानां दयां कुर्वन्ति साधवः आत्मौपम्येन भूतानां दयां कुर्वन्ति साधवः प्रत्याख्याने च दाने च सुखदुःखे प्रियाप्रिये प्रत्याख्याने च दाने च सुखदुःखे प्रियाप्रिये आत्मौपम्येन पुरुषः प्रमाणमधिगच्छति आत्मौपम्येन पुरुषः प्रमाणमधिगच्छति मातृवत्परदारेषु परद्रव्येषु लोष्टवत् मातृवत्परदारेषु परद्रव्येषु लोष्टवत् आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः आत्मवत् सर्वभूतेषु यः पश्यति स पण्डितः दरिद्रान् भरकौन्तेय
मा प्रयच्छेश्वरे धनम् दरिद्रान् हर कौन्तेय मा प्रयच्छेश्वरे धनम् व्याधितस्यौषधं पथ्यं नीरुजस्य किमौषधैः व्याधितस्यौषधं पथ्यं निरुद्धस्य किमौषधैः दातव्यमिति यद्दानं दीयतेनुपकारिणी दातव्यमिति यद्दानं दीयतेनुपकारिणी देशे काले च पात्रे च तद्दानं सात्विकं विदुः देशे काले च पात्रे च तद्दानं सात्विकं विदुः न धर्मशास्त्रं पठतीति कारणं न चापि वेदाध्ययनं दुरात्मनः धर्मशास्त्रं पठतीति कारणं न चापि वेदाध्ययनं दुरात्मनः स्वभाव एवात्र तथातिरिच्यते यथा प्रकृत्या मधुरङ्गवाम्पयः स्वभावैवात्र तथातिरिच्यते यथा प्रकृत्या मधुरं गवाम्पयः अवशेन्द्रियचित्तानाम् अस्ति स्नानमिव क्रिया अवशेन्द्रियचित्तानाम् अस्ति स्नानमिव क्रिया दुर्भगाभरणप्रायो ज्ञानं भारक्रियां विना दुर्भगाभरणप्रायो ज्ञानं भारक्रियां विना नदीनां शस्त्रपाणीनां नखिनां शृङ्गिणां तथा नदीनां शस्त्रपाणीनां नदीनां शृङ्गिणां तथा विश्वासो नैव कर्तव्यः स्त्रीषु राजकुलेषु च विश्वासो नैव कर्तव्यः स्त्रीषु राजकुलेषु च सर्वस्य हि परीक्ष्यन्ते स्वभावानेतरे गुणाः सर्वस्य हि परीक्ष्यन्ते स्वभावानेतरे गुणाः अतीत्य हि गुणान् सर्वान् स्वभावो मूर्ध्नि वर्तते अतीते हि गुणान् सर्वान् स्वभावो मूर्ध्नि वर्तते स हि गगनविहारी कल्मषध्वंसकारी वदन्तु विहारी कल्मषध्वंसकारी दशशतकरधारी ज्योतिषां मध्यचारी दशशतकरधारी ज्योतिषां मध्यचारी विधुरपि विधियोगात् ग्रस्यते राहुणाशौ विदुरपि विधियोगात् ग्रस्यते राहुणासौ लिखितमपि ललाटे प्रोज्झितुं कः समर्थः लिखितमपि ललाटे प्रोज्झितं कः समर्थः सुजीर्णमन्नं सुविचाक्षणश्रुतः जीर्णमन्नं सुविचाक्षणः सुधा सुशासिता स्त्री नृपति सुसेवितः सुशासिता स्त्री नृपति सुसेवितः सुचिन्त्य चोक्तं सुविचार्य यत्कृतं सुचिन्त्य चोक्तं सुविचार्य यत्कृतं सुदीर्घकालेऽपि न याति विक्रियाम् सुदीर्घकाले विनयाति विक्रियाम् वृद्धस्य वचनं ग्राह्यम् आपत्काले उपस्थिते वृद्धस्य वचनं ग्राह्यम् आपत्काले उपस्थिते सर्वत्रैवं विचारे च भोजनेऽप्यप्रवर्तनम् सर्वत्रैव विचारे च भोजने च प्रवर्तनम् शङ्काविसर्वमाक्रान्तम् अन्नं पानं च भूतले शङ्कावि सर्वमाक्रान्तम् अन्नं पानं च भूतले प्रवृत्तिः कुत्र कर्तव्या जीवितव्यं कथन्नु वा प्रवृत्ति कुत्र कर्तव्या जीवितव्यं कथं नु वा ईर्षिघ्रीणी त्वसन्तुष्टः क्रोधनो नित्यशङ्कितः ईर्षिघृणीतो सन्तुष्टः
क्रोधनो नित्यसंवितः परभाग्योपजीवी च षडेते दुःखभागिनः परभाग्योपजीवी च षडेते दुःखभागिनः सुमहान्त्यपि शास्त्राणि धारयन्तो बहुश्रुताः सुमहान्यापि शास्त्राणि धारयन्तो बहुश्रुताः चेत्तारसंशयानाञ्च क्लिश्यन्ते लोभमोहिताः चेत्तारसंशयानाञ्च क्लिश्यन्ते लोभमोहिताः लोभात् क्रोधप्रभवति लोभात् कामप्रजायते लोभात् क्रोधप्रभवति लोभात् कामप्रजायते लोभान्मोहश्च नाशश्च लोभपापस्य कारणम् लोभान्मोहस्य नाशश्च लोभपापस्य कारणम् असम्भवं हेममृगस्य जन्म तथापि रामो लुलुभे मृगाय असम्भवं हेम मृगस्य जन्म तथापि रामो लुलुभे मृगाय प्रायः समापन्न विपत्तिकाले धियोऽपि पुंसां मलिना भवन्ति प्रायो समापन्न विपत्तिकाले धियोऽपि पुंसां मलिना भवन्ति न गणस्याग्रतो गच्छेत् सिद्धे कार्ये समं फलम् न गणस्याग्रतो गच्छेत् सिद्धे कार्ये समं फलम् यदि कार्यविपत्तिः स्यात् मुखरस्तत्र हन्यते यदि कार्यविपत्तिः स्यात् मुखरस्तत्र हन्यते आपदामापतन्तीनां हितोऽप्यायाति हेतुताम् आपदामापतन्तीनां हितोऽप्यायाति हेतुताम् मातृजङ्घा हि वत्सस्य स्तम्भी भवति बन्धने मातृजङ्घा हि वत्सस्य स्तम्भी भवति बन्धने सबन्धुर्यो विपन्नानाम् आपदुद्धरणक्षमः सबन्धुर्यो विपन्नानाम् आपदुद्धरणक्षमः न तु भीतपरित्राण वस्तुपालम्भपण्डितः न तु भीतपरित्राणा वस्तुपालम्बपण्डितः विपदि धैर्यमथाव्युदये क्षमा सदशिवाक्पटुतायुधि विक्रमः विपदि धैर्यमथाभ्युदये क्षमा सदशिवाक्पटुतायुधि विक्रमः यशसि चाभिरुचिर्व्यसनं श्रुतौ प्रकृतिसिद्धमिदं हि महात्मनाम् यशसि चाभिरुचिर्व्यसनं श्रुतौ प्रकृतिसिद्धमिदं हि महात्मनाम् सम्पदि यस्य न हर्षो विपदि विषादो रणे च भीरुत्वम् सम्पदि यस्य न हर्षो विपदि विषादो रणे च विरुद्धम् तं भुवनत्रयतिलकं जनयति जननीषु तं विरलम् तं भुवनत्रयतिलकं जनयति जननीषु तं विरलम् षड्दोषा पुरुषेणेह हातव्या भूतिमिच्छता षड्दोषा पुरुषेणेह हातव्या भूतिमिच्छता निद्रा तन्द्रा भयं क्रोध आलस्यं दीर्घसूत्रता निद्रा तन्द्रा भयं क्रोध आलस्यं दीर्घसूत्रता अल्पानामपि वस्तूनां संहतिः कार्यसाधिका अल्पानामपि वस्तूनां संहति कार्यसाधिका तृणैर्गुणत्वमापन्नैः बध्यन्ते मत्तदन्तिनः त्रिणैर्गुणत्वमापन्नैः बध्यन्ते मत्तदन्तिनः संहति श्रेयसी पुंसां स्वकुलैरल्पकैरपि संहति श्रेयसी पुंसां स्वकुलैरल्पकैरपि तुषेणापि परित्यक्ता न प्ररोहन्ति तण्डुलाः तुषेणापि परित्यक्ता न प्ररोहन्ति तण्डुलाः
संहतास्तु हरन्त्येते मम जालं विहङ्गमाः सम्मतास्तु हरन्त्येते मम जालं विहङ्गमाः यदा तु विवदिष्यन्ति वशमेष्यन्ति ते तदा यदा तु विवदिष्यन्ति वशमेष्यन्ति मे तदा माता मित्रं पिता चेति स्वभावात्रितयं हितं माता मित्रं पिता चेति स्वभावात्रितयं हितं कार्यकारणतश्चान्ये भवन्ति हितबुद्धयः कार्यकारणतश्चान्ये भवन्ति हितबुद्धयः यस्य मित्रेण सम्भाषो यस्य मित्रेण संस्थितिः यस्य मित्रेण सम्भाषो यस्य मित्रेण संस्थितिः यस्य मित्रेण संलापः ततो नास्तिह पुण्यवान् यस्य मित्रेण संलापः ततो नास्ति पुण्यवान् यस्माच्च येन च यथा च यदा च यच्च यावच्च यत्र च शुभाशुभमात्मकर्म यस्माच्च येन च यथा च यदा च यच्च यावच्च यत्र शुभाशुभमात्मकर्म तस्माच्च तेन च तथा च तदा च तच्च तावच्च तत्र च विधातृवशादुपैति तस्माच्च तेन च तथा च तदा च तच्च तावच्च तत्र च विधातृवशादुपैति रोगशोकपरिताप बन्धनव्यसनानि च रोगशोकपरिताप बन्धनव्यसनानि च आत्मा परादवृक्षाणां फलान्येतानि देहिनाम् आत्मा परादवृक्षाणां फलान्येतानि देहिनाम् आपदर्थे धनं रक्षेत् दारान् रक्षेत् धनैरपि आपदर्थे धनं रक्षेत् दारान् रक्षेत् धनैरपि आत्मानं सततं रक्षेत् दारैरपि धनैरपि आत्मानं सततं रक्षेत् दारैरपि धनैरपि धनानि जीवितं चैव परार्थे प्राज्ञ उत्सृजेत् धनानि जीवितं चैव परार्थे प्राज्ञ उत्सृजेत् सनिमित्ते वरं त्यागो विनाशे नियते सति सन्निमित्ते वरं त्यागो धर्मार्थकाममोक्षाणां प्राणासंस्थितिहेतवः धर्मार्थकाममोक्षाणां प्राणसंस्थितिहेतवः तान्निघ्नता किन्न हतं रक्षता किन्न रक्षितम् तान्निघ्नता किन्न हतं रक्षता किन्न रक्षितम् जातिद्रव्यबलानां च साम्यमेषां मया सह जातिद्रव्यबलानां च साम्यमेषां मया सह मत्प्रभुत्वफलं ब्रूहि कदा किं तद्भविष्यति मत्प्रभुत्वं फलं ब्रूहि कदा किं तद्भविष्यति विना वर्तनमेवैते न त्यजन्ति ममान्तिकम् विना वर्तनमेवैते न त्यजन्ति ममान्तिकम् तन्मे प्राणव्ययेनापि जीवयैतान् ममाश्रितान् तन्मे प्राणव्ययेनापि जीवयैतान् ममाश्रितान् मां समुद्रपुरीशास्थि पूरितेऽत्र कलेवरे मां समुद्रपुरीशास्ति पुरीतेऽत्र कलेवरे विनश्वरे विहायास्थां यशः पालय मित्र मे विनश्वरे विहायास्थां यशः पालय मित्र मे यदि नित्यमनित्येन निर्मलं मलवाहिना यदि नित्यमनित्येन निर्मलं मलवाहिना यशः कायेन लभ्येत तन्न लब्धं भवेन्नु किम् यशः कायेन लभ्येत तन्न लब्धं भवेन्नु किम् शरीरस्य गुणानां च दूरमत्यन्तमन्तरम् शरीरस्य गुणानां च दूरमत्यन्तमन्तरम् शरीरं क्षणविध्वंसी
कल्पान्तस्थायिनो गुणाः शरीरं क्षणविध्वंसी कल्पान्तस्थायिनो गुणाः शरीरं क्षणविध्वंसी कल्पान्तस्थायिनो गुणाः शरीरं क्षणविध्वंसी कल्पान्तस्थायिनो गुणाः योऽधिकात् योजनशतात् पश्यति हामिशङ्खगः योऽधिकात् योजनशतात् पश्यति हामिशङ्खगः स एव प्राप्तकालस्तु पाशबन्धं न पश्यति स एव प्राप्तकालस्तु पाशबन्धं न पश्यति शशिदिवाकरयोर्ग्रहपीडनम् दिवाकरयोर्ग्रहपीडनं गजभुजङ्गमयोरपि बन्धनम् गजभुजङ्गमयोरपि बन्धनम् मतिमताञ्च विलोक्य दरिद्रताम् मतिमताञ्च विलोक्य दरिद्रताम् विधिरहो बलवानिति मे मतिः विधिरहो बलवानिति मे मतिः व्योमैकान्तविहारिणोऽपि विहगा सम्प्राप्नुवन्त्यापदम् व्योमैकान्तविहारिणोऽपि विहगा सम्प्राप्नुवन्त्यापदम् बध्यन्ते निपुणैरगाधसलिलान् मत्स्याः समुद्रादपि बध्यन्ते निपुणैरगाधसलिलान् मत्स्याः समुद्रादपि दुर्नीतं किमिहास्ति किं सुचरितं कस्थानलाभे गुणः दुर्नीतं किमिहास्ति किं सुचरितं कस्थानलाभे गुणः कालो हि व्यसनप्रसारितकरो गृह्णाति दूरादपि कालो हि व्यसनप्रसारितकरो गृह्णाति दूरादपि यानि कानि च मित्राणि कर्तव्यानि शतानि च यानि कानि च मित्राणि कर्तव्यानि शतानि च पश्यमोषिकमित्रेण कपोतामुक्तबन्धनाः पश्यमूषिकमित्रेण कपोतामुक्तबन्धनाः यद् येन युज्यते लोके बुधस्तत्तेन योजयेत् यद्येन युज्यते लोके बुधस्तत्तेन योजयेत् अहमन्नं भवान् भोक्ता कथं प्रीतिर्भविष्यति अहमन्नं भवान् भोक्ता कथं प्रीतिर्भविष्यति भक्ष्यभक्षकयो प्रीतिः विपत्ते कारणं मतम् भक्षभक्षकयो प्रीति विपत्ते कारणं मतम् शृगालात् पाशबद्धोऽसौ मृगकाकेन रक्षितः शृगालात् पाशबद्धोऽसौ मृगकाकेन रक्षितः अज्ञातकुलशीलस्य वासो देयो न कस्यचित् अज्ञातकुलशीलस्य वासो देयो न कस्यचित् मार्जारस्य हि दोषेण हतो गृध्रो जरद्गवः मार्जारस्य हि दोषेण हतो गृध्रो जरद्गवः तावद्भयस्य वेतव्यं यावद्भयमनागतम् तावद्भयस्य वेतव्यं यावद्भयमनागतम् आगतं तु भयं वीक्ष्य नरः कुर्याद् यथोचितम् आगतं तु भयं वीक्ष्य नरः कुर्यात् यथोचितम् जातिमात्रेण किं कश्चित् बध्यते पूज्यते क्वचित् जातिमात्रेण किं कश्चित् वर्ध्यते पूज्यते क्वचित् व्यवहारं परिज्ञाय वध्यपूज्योऽथवा भवेत् व्यवहारं परिज्ञाय वध्यपूज्योऽथवा भवेत् अरावप्युचितं कार्यम्
आतिथ्यं गृहमागते पराप्युचितं कार्यम् आतिथ्यं गृहमागते चेतु पार्श्वगतां छायां नोपसंहरते द्रुमः चेतुपार्श्वगतां छायां नोपसंहरते द्रुमः तृणानि भूमिरुदकं वाक्चतुर्थी च सुनृता तृणानि भूमिरुदकं वाक्चतुर्थी च सुनृता एतान्यपि शताङ्गेः नोच्छिद्यन्ते कदाचन एतान्यपि शताङ्गेः नोच्छिद्यन्ते कदाचन बालो वा यदि वा वृद्धो युवा वा गृहमागतः बालो वा यदि वा वृद्धो युवा वा गृहमागतः तस्य पूजा विधातव्या सर्वस्याभ्यागतो गुरुः तस्य पूजा विधातव्या सर्वस्याभ्यागतो गुरुः निर्गुणेष्वपि सत्त्वेषु दयां कुर्वन्ति साधवः निर्गुणेष्वपि सत्त्वेषु दयां कुर्वन्ति साधवः न हि संहरते ज्योत्स्नां चन्द्रश्चाण्डालविष्मनः न हि संहरते ज्योत्स्नां चन्द्रचाण्डालविष्मनः अतिथिर्यस्य भग्नाशो गृहात् प्रतिनिवर्तते अतिथिर्यस्य भग्नाशो गृहात् प्रतिनिवर्तते स तस्मै दुष्कृतं दत्त्वा पुण्यमादाय गच्छति स तस्मै दुष्कृतं दत्त्वा पुण्यमादाय गच्छति उत्तमस्यापि वर्णस्य नीचोऽपि गृहमागतः उत्तमस्यापि वर्णस्य नीचोऽपि गृहमागतः पूजनीयो यथा योग्यं सर्वदेवमयोतिथिः पूजनीयो यथा योग्यं सर्वदेवमयोतिथिः सर्वहिंसानिवृत्ताये नराः सर्वसहाश्चये सर्वहिंसानिवृत्ताये नराः सर्वसहाश्चये सर्वस्याश्रयभूताश्च ते नराः स्वर्गगामिनः सर्वस्याश्रयभूताश्च ते नराः स्वर्गगामिनः एक एव सुहृद्धर्मो निधनेऽप्यनुयाति यः एक एव सुहृद्धर्मो निधनेऽप्यनुयाति यः शरीरेण समं नाशं सर्वमन्यत्तु गच्छति शरीरेण समं नाशं सर्वमन्यत्तु गच्छति योऽति यस्य यदा मांसम् उभयो पश्यतान्तरम् योऽति यस्य यदा मांसम् उभयो पश्यतान्तरम् एकस्य क्षणिका प्रीतिः अन्यप्राणैर्विमुच्यते एकस्य क्षणिका प्रीतिः अन्यप्राणैर्विमुच्यते मर्तव्यमिति यद्दुःखं पुरुषस्योपजायते मर्तव्यमिति यद्दुःखं पुरुषस्योपजायते शक्यस्तेनानुमानेन परोऽपि परिरक्षितुम् सत्यस्तेनानुमानेन परोऽपि परिरक्षितुम् स्वच्छन्दवनजातेन साकेनापि प्रपूर्यते स्वच्छन्दवनजातेन साकेनापि प्रपूर्यते अस्य दग्धोदरस्यार्थे ककुर्यात् पातकं महत् अस्य दग्धोदरस्यार्थे कर्कुर्यात् पातकं महत् यत्र विद्वज्जनो नास्ति श्लाघ्यस्तत्राल्पधीरपि यत्र विद्वज्जनो नास्ति श्लाघ्यस्तत्राल्पधीरपि निरस्तपादपे देशे इरण्डोऽपि द्रुमायते निरस्तपादपे देशे एरण्डोऽपि द्रुमायते अयन्निजपरो वेति गणना लघुचेतसाम् अयं निजपरो वेति गणना लघुचेतसाम् उदारचरितानां तु
वसुधैव कुटुम्बकम् उदारचरितानां तु वसुधैव कुटुम्बकम् न कश्चित् कस्यचिन्मित्रं न कश्चित् कस्यचित् रिपुः न कश्चित् कस्यचित् मित्रं न कश्चित् कस्यचित् रिपुः व्यवहारेण मित्राणि जायन्ते रिपवस्तथा व्यवहारेण मित्राणि जायन्ते रिपवस्तथा आपत्सु मित्रं जानीयात् युद्धे शूरमृडे शुचिम् आपत्सु मित्रं जानीयात् युद्धे शूरमृडे शुचिम् भार्यां क्षीणेषु वित्तेषु व्यसनेषु च बान्धवान् भार्यां क्षीणेषु विद्येषु व्यसनेषु च बान्धवान् उत्सवे व्यसने चैव दुर्भिक्षे राष्ट्रविप्लवे उत्सवे व्यसने चैव दुर्भिक्षे राष्ट्रविप्लवे राजद्वारे श्मशाने च यस्तिष्ठति स बान्धवः राजद्वारे श्मशाने च यस्तिष्ठति स बान्धवः सुहृदां हितकामानां यशृणोति न भाषितम् सुहृदां हितकामानां यशृणोति न भाषितम् विपत्सन्निहिता तस्य स नरः शत्रुनन्दनः विपत्सन्निहिता तस्य स नरः शत्रुनन्दनः अपराधो न मे स्थिति नैतद्विश्वासकारणम् अपराधो न मे स्थिति नैतद्विश्वासकारणम् विद्यते हि नृशंसेभ्यो भयं गुणवतामपि विद्यते हि नृशंसेभ्यो भयं गुणवतामपि दीपनिर्वाणगन्धं च सुहृद्वाक्यमरुन्धतीम् दीपनिर्वाणगन्धं च सुहृद्वाक्यम् अरुन्धतीम् न जिघ्रन्ति न शृण्वन्ति न पश्यन्ति गतायुषः न जिघ्रन्ति न शृण्वन्ति न पश्यन्ति गतायुषः परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनम् परोक्षे कार्यहन्तारं प्रत्यक्षे प्रियवादिनम् वर्जयेतादृशं मित्रं विषकुम्भं पयोमुखम् वर्जयेतादृशं मित्रं विषकुम्भं पयोमुखम् संलापितानां मधुरैर्वचोभिः संलापितानां मधुरैर्वचोभिः मिथ्योपचारैश्च वशीकृतानां मिथ्योपचारैश्च वशीकृतानाम् आशावतां श्रद्धधतां च लोके आशावतां श्रद्धधतां च लोके किमर्थिनां वञ्चयितव्यमस्ति किमर्थिनां वञ्चयितव्यमस्ति उपकारिणि विश्रब्धे शुद्धमतौ यः समाचरति पापम् उपकारिणि विश्रब्धे शुद्धमतौ यः समाचरति पापम् तं जनमसत्यसन्नं भगवति वसुधे कथं वहसि तं जनमसत्यसन्तं भगवति वसुधे कथं वहसि दुर्जनेन समं सख्यं वैरं चापि न कारयेत् दुर्जनेन समं सख्यं वैरं चापि न कारयेत् उष्णो दहति चाङ्गारः शीतकृष्णायते करम् उष्णो दहति चाङ्गारः शीतकृष्णायते करम् दुर्जनप्रियवादी च नैतद्विश्वासकारणम् दुर्जनप्रियवादी च नैतद्विश्वासकारणम् मधु तिष्ठति जिह्वाग्रे हृदि हालाहलं विषम् मधुतिष्ठति जिह्वाग्रे हृदि हालाहलं विषम् त्रिभिर्वर्षैस्त्रिभिर्मासैः त्रिभिः पक्षैस्त्रिभिर्दिनैः त्रिभिर्वर्षैः त्रिभिर्मासैः त्रिभिर्पक्षैः त्रिभिर्दिनैः अत्युत्कटैः पापपुण्यैः रिहैव फलमश्नुते अत्युत्कटैः पापपुण्यैः इहैव फलमश्नुते भक्षितेनापि भवता
नाहारो मम पुष्कलः वर्षितेनापि भवता नाहारो मम पुष्कलः त्वयि जीवति जीवामि चित्रग्रीव इवानघ त्वयि जीवति जीवामि चित्रग्रीव इवानघ तिरश्चामपि विश्वासो दृष्टपुण्यैककर्मणाम् तिरस्सामपि विश्वासो दृष्टपुण्यैककर्मणाम् शतां हि साधुशीलत्वात् स्वभावो न निवर्तते सतामीशाशीलत्वात् स्वभावो न निवर्तते साधो प्रकोपितस्यापि मनो नायाति विक्रियाम् साधो प्रकोपितस्यापि मनो नायाति विक्रयाम् न हि तापयितुं शक्यं सागराम्भस्तृणोल्कया न हि तापयितुं शक्यं सागराम्भस्तृणोल्कया मार्जारो महिषो मेषः काकक्का पुरुषस्तथा मार्जारो महिषो मेष काकका पुरुषस्तथा विश्वासात् प्रभवन्त्येते विश्वासस्तत्र नो हितः विश्वासात् प्रभवन्ते ते विश्वासस्तत्र नो हितः शत्रुणा न हि सन्दध्यात् संश्लिष्टेनापि सन्धिना शत्रुणा न हि सन्दध्यात् संश्लिष्टेनापि सन्धिना सुतप्तमपि पानीयं शमयत्येव पावकम् सुतप्तमपि पानीयं शमयत्येव पावकम् दुर्जनपरिहर्तव्यो विद्ययालङ्कृतोऽपि सन् दुर्जनः परिहर्तव्यो विद्यायालङ्कृतोऽपि सन् मणिना भूषितः सर्पः किमसौ न भयङ्करः मणिना भूषितः सर्पः किमसौ न भयङ्करः यदशक्यं न तच्छक्यं यत्शक्यं शक्यमेव तत् यत् शक्यं न तत्शक्यं यत् शक्यं शक्यमेव तत् नोदके सकटं याति न च नौर्गच्छति स्थले नोदके सकटं याति न च नौर्गच्छति स्थले महताप्यर्थसारेण यो विश्वसिति शत्रुषु महताप्यर्थसारेण यो विश्वसिति शत्रुषु भार्यासु च विरक्तासु तदन्तं तस्य जीवनम् भार्यासु च विरक्तासु तदन्तं तस्य जीवनम् मृद्घटवत् सुखभेद्यो दुःसन्धानश्च दुर्जनो भवति ऋणघटवत् सुखवेद्यो दुःसन्धानश्च दुर्जनो भवति सुजनस्तु कनकघटवत् दुर्भेद्यश्चाशु सन्धेयः सुजनस्तु कनकघटवत् दुर्भेद्यश्चाशु सन्धेयः द्रवत्वात् सर्वलोहानां निमित्तात् मृगपक्षिणां द्रवत्वात् सर्वलोहानां निमित्तात् मृगपक्षिणां भयाल्लोभाच्च मूर्खाणां सङ्गतं दर्शनात् सताम् भयाल्लोभाच्च मूर्खाणां सङ्गतं दर्शनात् सताम् नारिकेलसमाकारा दृश्यन्ते हि सुहृज्जनाः नारिकेलसमाकारा दृश्यन्ते हि सुहृज्जनाः अन्ये वदरिकाकारा बहिरेव मनोहराः अन्ये वदरिकाकारा बहिरेव मनोहराः स्नेहच्छेदेऽपि साधूनां गुणानायान्ति विक्रियाम् स्नेहच्छेदेऽपि साधूनां गुणानायान्ति विक्रयाम् भङ्गेऽपि हि मृणालानाम् अनुबध्नन्ति तन्तवः भङ्गेऽपि मृणालानाम् अनुबध्नन्ति तन्तवः शुचित्वं त्यागिता शौर्यं सामान्यं सुखदुःखयोः शुचित्वं त्यागिता शौर्यं सामान्यं सुखदुःखयोः दाक्षिण्यं चानुरक्तिश्च सत्यता च सुहृद्गुणाः दाक्षिण्याचानुरक्तिश्च सत्यता च सुहृद्गुणाः
घर्मार्तन्न तथा सुशीतलजलै स्नानन्न मुक्तावली धर्मार्थं न तथा सुशीतलजलै स्नानं न मुक्तावली न श्रीखण्डविलेपनं सुखयति प्रत्यङ्गमप्यर्पितं न श्रीखण्डविलेपनं सुखयति प्रत्यङ्गमप्यर्पितम् प्रीत्यै सज्जनभाषितं प्रभवति प्रायो यथा चेतसः प्रीते सज्जनभासितं प्रभवति प्रायो यथा चेतसः सद्युक्त्या च परिष्कृतं सुकृतिनाम् आकृष्टिमन्त्रोपमम् सद्युक्त्या च परिष्कृतं सुकृतिनाम् आकृष्टमन्त्रोपमम् रहस्यभेदो याच्या च नैष्ठुर्यं चलचित्तता रहस्यभेदो याच्या च नैष्ठुर्यं चलचित्तता क्रोधो निश्चत्यता द्यूतम् एतन्मित्रस्य दूषणम् क्रोधो निःसत्यताद्यूतम् एतन्मित्रस्य दूषणम् पटुत्वं सत्यवादित्वं कथायोगेन बुध्यते पटुत्वं सत्यवादित्वं कथायोगेन बुध्यते अस्तब्धत्वमचापल्यं प्रत्यक्षेणावगम्यते अन्यथैव हि सौहार्दं भवेत् स्वच्छान्तरात्मनः अन्यथैव हि सौहार्दं भवेत् स्वच्छान्तरात्मनः प्रवर्ततेऽन्यथा वाणी साठ्योपहतचेतसः प्रवर्ततेऽन्यथा वाणी साठ्योपहतचेतसः मनस्यन्यद्वचस्यन्यद् कर्मण्यन्यद्दुरात्मनाम् मनस्यन्यद्वचस्यन्यद् कर्मण्यन्यद्दुरात्मनः मनस्येकं वचस्येकं कर्मण्येकं महात्मनाम् मनस्येकं वचस्येकं कर्मण्येकं महात्मनः स्थानभ्रष्टा न शोभन्ते दन्ताकेशा नखानराः स्थानभ्रष्टा न शोभन्ते दन्ताकेशा नखानराः इति विज्ञाय मतिमान् स्वस्थानं न परित्यजेत् इति विज्ञाय मतिमान् स्वस्थानं न परित्यजेत् स्थानमुत्सृज्य गच्छन्ति सिंहासत्पुरुषा गजाः स्थानमुत्सृज्य गच्छन्ति सिंहासत्पुरुषा गजाः तत्रैव निधनं यान्ति का पुरुषा मृगाः तत्रैव निधनं यान्ति का पुरुषा मृगाः को वीरस्य मनस्विनः स्वविषयः को वा विदेशस्मृतः को वीरस्य मनस्विनः स्वविषयः को वा विदेशस्मृतः यं द्वेषं श्रयते तमेव कुरुते बाहुप्रतापार्जितम् यं देशं श्रयते तमेव कुरुते बाहुप्रतापार्जितम् यदंष्ट्रानकलाङ्गलप्रहरणः सिंहो वनङ्गाहते यद्रष्टानकलाङ्गुलप्रहरणः सिंहो वनं गाहते तस्मिन्नेव हतद्विपेन्द्ररुधिरैः तृष्णां छिनत्यात्मनः तस्मिन्नेव हतद्विपेन्द्ररुधिरैः तृष्णां छिनत्यात्मनः चलत्येकेन पादेन तिष्ठत्येकेन बुद्धिमान् चलत्येकेन पादेन तिष्ठत्येकेन बुद्धिमान् नासमीक्ष्य परं स्थानं पूर्वमायातनं त्यजेत् नासमीक्ष्य परं स्थानं पूर्वमायातनं त्यजेत्
परोपदेशे पाण्डित्यं सर्वेषां सुकरं नृणां परोपदेशे पाण्डित्यं सर्वेषां सुकरं नृणां धर्मे सूयमनुष्ठानं कस्यचित्तु महात्मनः धर्मेषु यमनुष्ठानं कस्यचित्तु महात्मनः यस्मिन् देशे न सम्मानो न वृत्तिर्न च बान्धवः यस्मिन् देशे न सम्मानो न वृत्तिर्न च बान्धवः न च विद्यागमः कश्चित् तन्देशं परिवर्जयेत् न च विद्यागमः कश्चित् तं देशं परिवर्जयेत् धनिकश्रोत्रियो राजा नदी वैद्यस्तु पञ्चमः धनिकश्रोत्रियो राजा नदी वैद्यस्तु पञ्चमः पञ्च यत्र न विद्यन्ते तत्र वासं न कारयेत् पञ्च यत्र न विद्यन्ते तत्र वासं न कारयेत् तत्र मित्र न वस्तव्यं यत्र नास्ति चतुष्टयम् तत्र मित्रं यत्र नास्ति चतुष्टयम् ऋणदाता च वैद्यश्च श्रोत्रियस्य जलानदी ऋणदाता च वैद्यश्च श्रोत्रियः स जलानदी लोकयात्रा भयं लज्जा दाक्षिण्यं त्यागशीलता लोकयात्रा भयं लज्जा दाक्षिण्यं त्यागशीलता पञ्च यत्र न विद्यन्ते न कुर्यात् तत्र संस्थितम् पञ्च यत्र न विद्यन्ते न कुर्यात् यत्र संस्थितम् बालो वा यदि वा वृद्धो युवा वा गृहमागतः बालो वा यदि वा वृद्धो युवा वा गृहमागतः तस्य पूजा विधातव्या सर्वत्राभ्यागतो गुरुः तस्य पूजा विधातव्या सर्वत्राभ्यागतो गुरुः गुरुरग्निर्द्विजातीनां वर्णानां ब्राह्मणो गुरुः गुरुरग्निर्द्विजातीनां वर्णानां ब्राह्मणो गुरुः पतिरेको गुरुस्त्रीणां सर्वत्राभ्यागतो गुरुः पतिरेको गुरुस्त्रीणां सर्वत्राभ्यागतो गुरुः उत्तमस्यापि वर्णस्य नीचोऽपि गृहमागतः उत्तमस्यापि वर्णस्य नीचोऽपि गृहमागतः पूजनीयो यथा योग्यं सर्वदेवमयोतिथिः पूजनीयो यथा योग्यं सर्वदेवमयोतिथिः मुखं प्रसन्नं विमला च दृष्टिः मुखं प्रसन्नं विमला च दृष्टिः कथानुरागो मधुरा च वाणी कथानुरागो मधुरा च वाणी स्नेहोऽधिकः सम्भ्रमदर्शनं च स्नेहोऽधिकसम्भ्रमदर्शनं च सदानुरक्तस्य जनस्य लक्ष्म सदानुरक्तस्य जनस्य लक्ष्म अदृष्टिदानं कृतपूर्वनाशनम् अदृष्टिदानं कृतपूर्वनाशनम् अमाननं दुश्चरितानुकीर्तनम् अमाननं दुश्चरितानुकीर्तनम् कथाप्रसङ्गेन च नाम विस्मृतिः कथाप्रसङ्गेन च नाम विस्मृतिः विरक्तभावस्य जनस्य लक्षणम् विरक्तभावस्य जनस्य लक्षणम् धनवान् बलवान् लोके सर्वत्र सर्वदा धनवान् बलवान् लोके सर्वत्र सर्वदा प्रभुत्वं धनमूलं हि राज्यामप्युपजायते प्रभुत्वं धनमूलं हि राज्यामप्युपजायते धनेन बलवान् लोको धनाद् भवति पण्डितः धनेन बलवान् लोको
धनात् भवति पंडितः। पश्यैनं मूषिकं पापं स्वजातिसमताङ्गतम्। पश्यैनं मूषिकं पापं स्वजातिसमताङ्गतम्। अर्थेन तु विहीनस्य पुरुषस्याल्पमेधसः। अर्थेन तु विहीनस्य पुरुषस्याल्पमेधसः। क्रिया सर्वा विनश्यन्ति ग्रीष्मे कुशरितो यथा। क्रिया सर्वा विनश्यन्ति ग्रीष्मे कुशरितो यथा। यस्यार्थास्तस्य मित्राणि यस्यार्थास्तस्य बान्धवाः। यस्यार्थास्तस्य मित्राणि यस्यार्थास्तस्य बान्धवाः। यस्यार्थास पुमान् लोके यस्यार्थास हि पंडितः। यस्यार्थास पुमान् लोके यस्यार्थास हि पंडितः। अपुत्रस्य गृहं शून्यं सन्मित्ररहितस्य च। अपुत्रस्य गृहं शून्यं सन्मित्ररहितस्य च। मूर्खस्य च दिशः शून्या सर्वशून्या दरिद्रता। मूर्खस्य च दिशा शून्या सर्वशून्या दरिद्रता। दरिद्रान्मरणाद्वापि दारिद्र्यमवरं स्मृतम्। दरिद्र्यमरणाद्वापि दारिद्र्यमवरं स्मृतम्। अल्पक्लेशेन मरणं दारिद्र्यमतिदुःसहम्। अल्पक्लेशेन मरणं दारिद्र्यमिति दुस्सहम्। तानीन्द्रियाण्यविकलानि तदेव नाम। तानीन्द्रियाण्यविकलानि तदेव नाम। सा बुद्धिरप्रतिहता वचनं तदेव। सा बुद्धिरप्रतिहता वचनं तदेव। अर्थोष्मणा विरहितः पुरुषस्य एव। अर्थोष्मणा विरहितः पुरुषस्य एव। यन्यक्षणेन भवतीति विचित्रमेतत्। अन्यक्षणेन भवतीति विचित्रमेतत्। अत्यन्तविमुखे दैवे व्यर्थे यत्ने च पौरुषे। अत्यन्तविमुखे दैवे व्यर्थे यत्ने च पौरुषे। मनस्विनो दरिद्रस्य वनादन्यत् कुतः सुखम्। मनस्विनो दरिद्रस्य वनादन्यत् कुतः सुखम्। मनस्वी म्रियते कामं कार्पण्यं न तु गच्छति। मनस्वी म्रियते कामं कार्पण्यं न तु गच्छति। अपि निर्वाणमायाति नानलो याति शीतलाम्। अपि निर्वाणमायाति नानलो याति शीतलाम्। अपि निर्वाणमायाति नानलो याति शीतताम्। अपि निर्वाणमायाति नानलो याति शीतताम्। कुसुमस्तबकस्येव द्वे वृत्ति तु मनस्विनः। कुसुमस्तबकस्येव द्वे वृत्ति तु मनस्विनः। सर्वेषां मूर्ध्नि वा तिष्ठेत् विशीर्येत वनेऽथवा। सर्वेषां मूर्ध्नि वा तिष्ठेत् विशीर्येत वनेऽथवा। अर्थनाशं मनस्तापं गृहे दुश्चरितानि च। अर्थनाशं मनस्तापं गृहे दुश्चरितानि च। वञ्चनं चापमानं च मतिमान्न प्रकाशयेत्। वञ्चनं चापमानं च मतिमान्न प्रकाशयेत्। वरं विववहीनेन प्राणैः सन्तर्पितो नलः। वरं विववहीनेन प्राणैः सन्तर्पितो नलः। नोपचारपरिभ्रष्टः कृपणप्रार्थ्यते जनः। नोपचारपरिभ्रष्टः कृपणप्रार्थ्यते जनः। दारिद्र्याद्रियमेति ह्रीपरिगत
सत्वात् परिभ्रश्यते दारिद्र्यमेति विपरिगता सत्त्वात् परिभ्रश्यते निसत्त्वपरिभूयते परिभवान् निर्वेदमापद्यते निसत्त्वात् परिभूयते परिभवान् निर्वेदमापद्यते निर्विण्णशुचमेति शोकपीहितो बुद्ध्या परित्यज्यते निर्विण्णशुचमेति शोकपीहितो बुद्ध्या परित्यज्यते निर्बुद्धिक्षयमेत्यहो निधनता सर्वापदामास्पदम् निर्बुद्धिक्षयमेत्यहो निधनता सर्वापदामास्पदम् वरं मौनं कार्यं न च वचनमुक्तं यदनृतं वरं मौनं कार्यं न च वचनमुक्तं यदनृतं वरं क्लैव्यं पुंसां न च परकलत्राभिगमनम् वरं दैव्यं पुंसां न च परकलत्राभिगमनम् वरं प्राणत्यागो न च पिशुनवाक्येष्वभिरुचि वरं प्राणत्यागो न च पिशुनवाक्येष्वभिरुचिः वरं वीक्षाशीत्वं न च परधनास्वादनसुखम् वरं वीक्षाशीत्वं न च परधनास्वादनसुखम् वरं शून्याशाला न च खलु वरो दुष्टवृषभो वरं शून्यशाला न च खलु वरो दुष्टवृषभो वरं वेश्यापत्नी न पुनरविनीता कुलवधूः वरं वेश्यापत्नी न पुनरविनीता कुलवधूः वरं वासोरण्ये न पुनरविवेकाधिपुपपुरे वरं वासोरण्ये न पुनरविवेकाधिपपुरे वरं प्राणत्यागो न पुनरधमानामुपगमः वरं प्राणत्यागो न पुनरधमानामुपगमः सेवेव मानमखिलं ज्योत्स्नेव तमो जरेव लावण्यम् सेवेरमानमखिलं ज्योत्स्नेव तमो जरेव लावण्यम् हरिहरस्कथेव दुरितं गुणशतमय्यर्थिता हरति हरिहरकथेव दुरितं गुणशतमप्यर्थिता हरति आर्या छन्दमा अलिकति लयमा एकबद्धता हुँदैन रोगी चिरप्रवासी परान्नभोजी परावसतशायी रोगी चिरप्रवासी परान्नभोजी परावसतशायी यज्जीवति तन्मरणं यन्मरणं शोष्य विश्रामः यज्जीवति तन्मरणं यन्मरणं शोष्य विश्रामः लोभेन बुद्धिश्चलति लोभो जनयते तृषाम् लोभेन बुद्धिश्चलति लोभो जनयते तृषाम् तृषार्तो दुःखमाप्नोति परत्रेह च मानवः तृषार्तो दुःखमाप्नोति परत्रेह च मानवः धनलुब्धो ह्यसन्तुष्टो नियतात्मा जितेन्द्रियः धनलुब्धो ह्यसन्तुष्टो नियतात्मा जितेन्द्रियः सर्वा एवापदस्तस्य यस्य तुष्टं न मानसम् सर्वा एव पदस्तस्य यस्य तुष्टं न मानसम् सर्वा सम्पत्तयस्तस्य
संतुष्टं यस्य मानसम् सर्वासम्पत्तयस्तस्य सन्तुष्टं यस्य मानसम् उपानद्गूढपादस्य ननु चर्मावृतेव भूः उपानद्गूढपादस्य ननु चर्मावृतेव भूः सन्तोषामृततृप्तानां यत्सुखं शान्तचेतसाम् सन्तोषामृततृप्तानां यत्सुखं शान्तचेतसाम् कुतस्तद्धनलुब्धानां इतस्येतश्च धावताम् तेनाधीतं श्रुतं तेन तेन सर्वमनुष्ठितम् येनाशा पृष्ठतः कृत्वा नैराश्यमवलम्बितम् असेवितेश्वरद्वारम् अदृष्टविरहव्यथम् अनुक्तक्लीववचनं धन्यं कस्यापि जीवनम् न योजनशतं दूरं बाह्यमानस्य तृष्णया सन्तुष्टस्य करप्राप्ते व्यर्थे भवति नादरः को धर्मो भूतदया किं सौख्यं नित्यमरोगिता जगति कस्नेहः सद्भावः किं पाण्डित्यं परिच्छेदः परिच्छेदो हि पाण्डित्यं यदापन्ना विपत्तयः अपरिच्छेदकर्तॄणां विपदस्युपदे पदे त्यजेदेकं कुलस्यार्थे ग्रामस्यार्थे कुलं त्यजेत् ग्रामं जनपदस्यार्थे आत्मार्थे पृथिवीं त्यजेत् पानीयं वा निरायासं स्वाद्वन्नं वा भयोत्तरम् विचार्य खलु पश्यामि तत्सुखं यत्र निर्वृतिः वरं वनं व्याघ्रगजेन्द्रसेवितं द्रुमालयपत्रफलाम्बुभक्षणम् तृणानि शय्यावसनं च वल्कलं न बन्धुमध्ये धनहीनजीवनम् संसारविषवृक्षस्य द्वे एव रसवत्फले काव्यामृतरसास्वादः सङ्गमः सज्जनैः सह सत्सङ्गस्केशवे भक्तिः गंगां भसि निमज्जनम् असारे खलु संसारे त्रीणि साराणि भावयेत्
अर्धापादरजोपमा गिरिनदी वेगोपमं यौवनम् अर्धापादरजोपमा गिरिनदी वेगोपमं यौवनम् आयुष्यं जललोलबिन्दुचपलं फेनोपमं जीवनम् आयुष्यं जललोलबिन्दुचपलं फेनोपमं जीवनम् धर्मं यो न करोति निश्चलमतिः स्वर्गार्गलोद्घाटनम् धर्मं यो न करोति निश्चलमतिः स्वर्गार्गलोद्घाटनम् पश्चात्तापहतो जरापरिणतः शोकाग्निना दह्यते उपार्जितानां वित्तानां त्याग एव हि रक्षणम् उपार्जितानां वित्तानां त्याग एव हि रक्षणम् तडागोदरसंस्थानां परिवाह इवाम्भसाम् तडागोदरसंस्थानां परिवाह इवाम्भसाम् यदधोदक्षितौ वित्तं निचखानमितं पचः यदोदक्षितौ वित्तं निचखानमितं पचः तदधो निलयं गन्तुं चक्रे पन्थानमग्रतः तदतो निलयं गन्तुं चक्रे पन्थानमग्रतः निजसौख्यं निरुन्धानो यो धनार्जनमिच्छति निजसौख्यं निरुन्धानो यो धनार्जनमिच्छति परार्थभारवाहीव सक्लेशस्यैव भाजनम् परार्थभारवाहीव सक्लेशस्यैव भाजनम् दानोपभोगहीनेन धनेन धनिनो यदि दानोपभोगहीनेन धनेन धनिनो यदि भवामः खिन्न तेनैव धनेन धनिनो वयम् भवामः खिन्न तेनैव धनेन धनिनो वयम् धनेन किं यो न ददाति नाश्नुते धनेन किं यो न ददाति नाश्नुते बलेन किं यश्च रिपून्न बाधते बलेन किं यश्च रिपून्न बाधते श्रुतेन किं यो न च धर्ममाचरेत् श्रुतेन किं यो न च धर्ममाचरेत् किमात्मना यो न जितेन्द्रियो भवेत् किमात्मना यो न जितेन्द्रियो भवेत् असम्भोगेन सामान्यं कृपणस्य धनं परैः असम्भोगेन सामान्यं कृपणस्य धनं परैः अस्येदमिति सम्बन्धो हानौ दुःखेन गम्यते अस्येदमिति सम्बन्धो हानौ दुःखेन गम्यते न देवाय न विप्राय न बन्धुभ्यो न चात्मने न देवाय न विप्राय न बन्धुभ्यो न चात्मने कृपणस्य धनं याति बह्नितस्करपार्थिवैः कृपणस्य धनं याति बह्नितस्करपार्थिवैः दानं प्रियवाक्सहितं ज्ञानमगर्वं क्षमान्वितं शौर्यं दानं प्रियवाक्सहितं ज्ञानमगर्वं क्षमान्वितं शौर्यं त्यागसहितं च वित्तं दुर्लभमेतच्चतुर्भद्रम् त्यागसहितं च वित्तं दुर्लभमेतच्चतुर्भद्रम् कर्तव्यसञ्चयो नित्यं कर्तव्यो नातिसञ्चयः कर्तव्यसञ्चयो नित्यं कर्तव्यो नातिसञ्चयः पश्य सञ्चयशीलोऽसौ धनुषा जम्बुको हतः धनुषा जम्बुको हतः जलमग्निर्विषं शस्त्रं
क्षुद्व्याधिपतनं गिरेः जलमग्निर्विषं सहस्रं क्षुद्व्याधिपतनं गिरेः निमित्तं किञ्चिदासाद्य देहि प्राणैर्विमुच्यते निमित्तं किञ्चिदासाद्य देहि प्राणैर्विमुच्यते अचिन्तितानि दुःखानि यथैवा यान्ति देहिनाम् अचिन्तितानि दुःखानि यथैवा यान्ति देहिनाम् सुखान्यपि तथा मन्ये दैवमात्रातिरिच्यते सुखान्यपि तथा मन्ये दैवमात्रातिरिच्यते मांसमेकं नरो याति द्वौ मासौ मृगशूकरौ मांसमेकं नरो याति द्वौ मासौ मृगशूकरौ अहिरेकं दिनं याति अद्य भक्ष्यो धनुर्गुणः अहिरेकं दिनं याति अद्य भक्ष्यो धनुर्गुणः यद्ददाति यदश्नाति तदेव धनिनो धनम् यद्ददाति यदश्नाति तदेव धनिनो धनम् अन्ये मृतस्य क्रीडन्ते दारैरपि धनैरपि अन्ये मृतस्य क्रीडन्ति दारैरपि धनैरपि यद्ददासि विशिष्टेभ्यो यश्चास्नासि दिने दिने यद्ददासि विशिष्टेभ्यो यश्चास्नासि दिने दिने तत्ते वित्तमहं मन्ये शेषं कस्यापि रक्षसि तत्ते वित्तमहं मन्ये शेषं कस्यापि रक्षसि प्राप्यमभिवाञ्छन्ति नष्टं नेच्छन्ति शोचितुं न प्राप्यमभिवाञ्छन्ति नष्टं नेच्छन्ति शोचितुम् आपत्स्वपि न मुह्यन्ति नरा पण्डितबुद्धयः आपत्स्वपि न मुह्यन्ति नरा पण्डितबुद्धयः शास्त्राण्यधीत्यापि भवन्ति मूर्खा शास्त्राण्यधीत्यापि भवन्ति मूर्खा यस्तु क्रियावान् पुरुषस्य विद्वान् यस्तु क्रियावान् पुरुषः विद्वान् सुचिन्तितं चौषधमातुराणां सुचिन्तितं चौषधमातुराणां न नाममात्रेण करोत्यरोगम् न नाममात्रेण करोत्यरोगम् न स्वल्पमप्यध्यवसाय भीरो करोति विज्ञानविधिर्गुणं हि स्वल्पमप्यध्यवसाय वीरो करोति विज्ञानविधिर्गुणं हि अन्धस्य किं हस्ततलस्थितोऽपि प्रकाशयत्यर्थमिह प्रदीपः अन्धस्य किं हस्ततलस्थितोऽपि प्रकाशयत्यर्थमिह प्रदीपः सुखमापतितं सेव्यं दुःखमापतितं तथा सुखमापतितं सेव्यं दुःखमापतितं तथा चक्रवत् परिवर्तन्ते दुःखानि च सुखानि च चक्रवत् परिवर्तन्ते दुःखानि च सुखानि च निपानमिव मण्डूकाः शरपूर्णमिवाण्डजाः निपानमिव मण्डूका सरपूर्णामिवाण्डजा सोद्योगं नरमायान्ति विवशा सर्वसम्पदः सोद्योगं नरमायान्ति विवशा सर्वसम्पदः उत्साहसम्पन्नमदीर्घसूत्रं क्रियाविदिज्यं व्यसनेष्वशक्तम् उत्साहसम्पन्नमदीर्घसूत्रं क्रियाविदिज्यं व्यसनेष्वशक्तम् शूरं कृतज्ञं दृढसौहृदं च लक्ष्मी स्वयं याति निवासहेतो शूरं कृतज्ञं दृढसौहृदं च लक्ष्मी स्वयं याति निवासहेतो
विनाप्यर्थैर्वीरः स्पृशति बहुमानोन्नतिपदम् विनाप्यर्थैर्वीरः स्पृशति बहुमानोन्नतिपदम् समायुक्तोऽप्यर्थैः परिभवपदं याति कृपणः समायुक्तोऽप्यर्थैः परिभवपदं याति कृपणः स्वभावादुद्भूतां गुणसमुदयावाप्तिविषयाम् स्वभावादुद्भूतां गुणसमुदयावाप्तिविषयाम् द्युतिं शैहिं श्वाकिं धृतकनकमालोऽपि लभते द्युतिं शैलीं स्वाकिं धृतकनकमालोऽपि लभते धनवानिति मदस्ते किं गतविभवो विषादमुपयासि धनवानिधिः मदस्ते किं गतविभवो विषादमुपयासि करनिहतकन्दुकशमाः पातोत्पाता मनुष्याणाम् वृत्त्यर्थं नातिचेष्टेत सा हि धात्रैव निर्मिता विद्यार्थं नातिचेष्टेत सा हि धात्रैव निर्मिता गर्भादुत्पतिते जन्तौ मातुः प्रस्रवतस्तनौ गर्भादुत्पतिते जन्तौ मातुः प्रस्रवतस्तनौ येन शुक्लीकृता हंसाः शुकाश्च हरिति कृताः येन शुक्लीकृता हंसा सुगाश्च हरिति कृता मयूराश्चित्रिता येन सते वृत्तिं विधास्यति मयूराश्चित्रिता येन सते वृत्तिं विधास्यति जनयन्त्यजनैर्दुःखं तापयन्ति विपत्तिषु जनयन्त्यर्जनिं दुःखं तापयन्ति विपत्तिषु मोहयन्ति च सम्पत्तौ कथमर्था सुखावहाः मोहयन्ति च सम्पत्तौ कथमर्था सुखावहाः धर्मार्थं यस्य वित्तेहा वरं तस्य निरीहता धर्मार्थं यस्य विद्येहा वरं तस्य निरीहता प्रक्षालनाद्धिपङ्कस्य दूरादस्पर्शनं वरम् प्रक्षालनादिपङ्कस्य दूरादस्पर्शनं वरम् यथा यामीशमाकाशे पक्षिभिस्वापदैर्भुवि यथा नामीशमाकाशे पक्षिभिस्वापदैर्भुवि भक्ष्यते सलिले मत्स्यैस्तथा सर्वत्र वित्तवान् भक्ष्यते सलिले मत्स्ये तथा सर्वत्र वित्तवान् राजतः सलिलादग्नेः चौरतस्वजनादपि राजतः सलिलादग्ने चौरतस्वजनादपि भयमर्थवतां नित्यं मृत्यो प्राणभृतामिव वयमर्थवतां नित्यं मृत्यो प्राणभृतामिव जन्मनि क्लेशबहुले किन्नु दुःखमतः परम् जन्मनि क्लेशबहुले किन्नु दुःखमतः परम् इच्छा सम्पद्यतो नास्ति यच्चेच्छा न निवर्तते इच्छा सम्पद्यतो नास्ति यच्चेच्छा न निवर्तते धनं तावद् सुलभं लब्धं कृच्छ्रेण पाल्यते धनं तावत् सुलभं धनं कृच्छ्रेण पाल्यते लब्धनाशो यथा मृत्युः तस्मादेतन्न चिन्तयेत् लब्धनाशो यथा मृत्युः तस्मादेतद् न चिन्तयेत् सा तृष्णा चेत् परित्यक्ता कुदरिद्रक्क ईश्वरः सा तृष्णा चेत् परित्यक्ता को दरिद्रः ईश्वरः तस्याश्चेत् प्रसरो दत्तो दास्यं च शिरसि स्थितम् तस्याश्चेत् प्रसरो दत्तो दास्यं च शिरसि स्थितम् यद्यदेव हि वाञ्छेत
ततो वाञ्छा प्रवर्तते। यद्यदेव वाञ्छेत ततो वाञ्छा प्रवर्तते। प्राप्त एवार्थतः सोऽर्थो यतो वाञ्छा निवर्तते। प्राप्त एवार्थतः सोऽर्थो यतो वाञ्छा निवर्तते। आमरणान्ता प्रणयाः कोपास्तत्क्षणभङ्गुराः। आमरणान्ता प्रणया कोपास्तत्क्षणभङ्गुरा। परित्यागश्च निःसङ्गा भवन्ति हि महात्मनाम्। परित्यागश्च निःसङ्गा भवन्ति हि महात्मनाम्। सन्त एव सतां नित्यम् आपदुद्धरणक्षमाः। सन्त एव सतां नित्यम् आपदुद्धरणक्षमाः। गजानां पङ्कमग्नानां गजा एव धुरन्धराः। गजानां पङ्कमग्नानां गजा एव धुरन्धराः। श्लाघ्य स एको भुवि मानवानां। श्लाघ्य स एको भुवि मानवानां। स उत्तमः सत्पुरुषः स धन्यः। स उत्तमः सत्पुरुषः स धन्यः। यस्यार्थिनो वा शरणागता वा। यस्यार्थिनो वा शरणागता वा। नाशा विभङ्गा विमुखा प्रयान्ति। नासा विभङ्गा विमुखा प्रयान्ति। लोभाद्वातभयाद्वापि यस्त्यजेत् शरणागतम्। लोभाद्वातभयाद्वापि यस्त्यजेत् शरणागतम्। ब्रह्महत्या समं तस्य पापमाहुर्मनीषिणः। ब्रह्महत्या समं तस्य पापमाहुर्मनीषिणः। औरसं कृतसम्बन्धं तथा वंशक्रमागतम्। औरसं कृतसम्बन्धं तथा वंशक्रमागतम्। रक्षकं व्यसनेभ्यश्च मित्रं ज्ञेयं चतुर्विधम्। रक्षकं व्यसनेभ्यश्च मित्रं ज्ञेयं चतुर्विधम्। अंभांसि जलजन्तूनां दुर्गं दुर्गनिवासिनाम्। अंभांसि जलजन्तूनां दुर्गं दुर्गनिवासिनां। स्वभूमि स्वापदादीनां राज्यां सैन्यं परं बलम्। स्वभूमि स्वापदादीनां राज्यं सैन्यं परं बलम्। उपायेन हि यच्छक्यं न तच्छक्यं पराक्रमैः। उपायेन हि यच्छक्यं न तच्छक्यं पराक्रमैः। शृगालेन हतो हस्ति गच्छता पङ्कवर्त्मना। शृगालेन हतो अस्ति गच्छता पङ्कवर्त्मना। कुलाचारजनाचारैः अतिशुद्धप्रतापवान्। कुलाचारजनाचारैः अतिशुद्धप्रतापवान्। धार्मिको नीतिकुशलः स स्वामी युज्यते भुवि। धार्मिको नीतिकुशलः स स्वामी युज्यते भुवि। पर्जन्यैव भूतानाम् आधारपृथिवीपतिः। पर्जन्यैव भूतानाम् आधारपृथिवीपतिः। विकलेऽपि हि पर्जन्ये जीव्यते न तु भूपतौ। विकलेऽपि पर्जन्ये जीव्यते न तु भूपतौ। नियतविषयवर्ती प्रायसो दण्डयोगात्। नियतविषयवर्ती प्रायसो दण्डयोगात्। जगति परवशेऽस्मिन् दुर्लभः साधुवृत्तः। जगति परवशेऽस्मिन् दुर्लभः साधुवृत्तः। कृशमपि विकलं वा व्याधितं वा धनं वा। कृशमपि विकलं वा व्याधितं वा धनं वा। पतिमपि कुलनारी दण्डभीत्याभ्युपैति। पतिमपि कुलनारी दण्डभीत्याभ्युपैति। राजानं प्रथमं विन्देत् ततो भार्यां ततो धनम्। राजानं प्रथमं विन्देत् ततो भार्यां ततो धनम्। राजन्यसति लोकेऽस्मिन् कुतो भार्या कुतो धनम्। राजन्यसति लोकेऽस्मिन्
कुतो भार्या कुतो धनम् यदा सत्संगरहितो भविष्यसि भविष्यसि यदा सत्संगरहितो भविष्यसि भविष्यसि यदा सज्जनगोष्ठीषु पतिष्यसि पतिष्यसि यदा सज्जनगोष्ठीषु पतिष्यसि पतिष्यसि एकस्य दुःखस्य न यावदन्तं गच्छाम्यहं पारमिवार्णवस्य एकस्य दुःखस्य न यावदन्तं गच्छाम्यहं पारमिवार्णवस्य तावद्वितीयं समुपस्थितं मे छिद्रेष्वनर्था बहुलीभवन्ति तावद्वितीयं समुपस्थितं मे छिद्रेष्वनर्था बहुलीभवन्ति भावजं तु यन्मित्रं भाग्ये नैवाभिजायते स्वभावतं तु यन्मित्रं भाग्ये नैवाभिजायते तदकृत्रिमसौहार्द्रम् आपत्स्वपि न मुञ्चति तदकृत्रिमसौहार्दम् आपत्स्वपि न मुञ्चति न मातरि न दारेषु न सौदर्येण चात्मजे न मातरि न दारेषु न सौदर्येण चात्मजे विश्वासस्तादृशः पुंसां यादृङ्मित्रे स्वभावजे विश्वासस्तादृशः पुंसां यादृङ्मित्रे स्वभावजे स्वकर्मसन्तानविचेष्टितानि कालान्तरावर्ति शुभाशुभानि स्वकर्मसन्तानविचेष्टितानि कालान्तरावर्ति शुभाशुभानि इहैव दृष्टानि मयैव तानि जन्मान्तराणि वदशान्तराणि इहैव दृष्टानि मयैव तानि जन्मान्तराणि वदशान्तराणि कायसन्निहितापाय सम्पदपदमापदाम् कायसन्निहितापाय सम्पदपदमापदम् समागमाशापगमाः सर्वमुत्पादिभङ्गुरम् समागमाशापगमा सर्वैमुत्पादिभङ्गुरम् शोकारातिभयत्राणं प्रीतिविश्रम्भभाजनम् शोकारातिभयत्राणं प्रीतिविश्रम्भभाजनम् केन रत्नमिदं सृष्टं मित्रमित्यक्षरद्वयम् येन रत्नमिदं सृष्टं मित्रमित्यक्षरद्वयम् नेत्रं प्रीतिरसायनं नयनयो रानन्दनं चेतसः नेत्रं प्रीतिरसायनं नयनयो रानन्दनं चेतसा पात्रं यत् सुखदुःखयोषममिदं पुण्यात्मना लभ्यते सुखदुःखयो सममिदं पुण्यात्मना लभ्यते ये चान्ये सुहृदसमृद्धिसमये द्रव्याभिलाषाकुला ये चान्ये सुहृदसमृद्धिसमये द्रव्याभिलाषाकुला ते सर्वत्र मिलन्ति तत्त्वनिकष ग्रावातु तेषां विपत् ते सर्वत्र मिलन्ति तत्त्वनिकष ग्रावातु तेषां विपत् यो ध्रुवाणि परित्यज्य अध्रुवाणि निषेवते यो ध्रुवाणि परित्यज्य अध्रुवाणि निषेवते ध्रुवाणि तस्य नश्यन्ति अध्रुवन्नष्टमेव हि ध्रुवाणि तस्य नश्यन्ति अध्रुवं नष्टमेव हि मित्रं यान्तु च सज्जना जनपदैर्लक्ष्मीशमा लभ्यताम् मित्रं यान्तु ससज्जना जनपदैर्लक्ष्मीशमा लभ्यताम् भूपाला परिपालयन्तु वसुधां
शश्वत स्वधर्मे स्थिताः भूपाला परिपालयन्तु वसुधां शश्वत्स्वधर्मे स्थिताः आस्तां जानसतुष्टयेषु कृतीनां नीतिर्नवोऽध्येववः आस्तां मानसतुष्टयेषु कृतीनां नीतिर्नवोऽध्येववः कल्याणं कुरुतां जनस्य भगवान् चन्द्रार्धचूडामणिः कल्याणं कुरुतां जनस्य भगवान् चन्द्रार्धचूडामणिः कल्याणं कुरुतां जनस्य भगवान् चन्द्रार्धचूडामणिः कल्याणं कुरुतां जनस्य भगवान् चन्द्रार्धचूडामणिः। अस्तु, नमो नमः, धन्यवादः। ॐ